नानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणम् सूत्रभाष्यकृतो वन्दे भगवन्तो पुनः पुनः। इदानीम् अतिदेशेन अग्रिमं वाक्यमस्ति। अग्रिमम् अधिकरणम् प्राणाधिकरणं। तत्रापि प्राण इति कः तत् अत्र विचार्यते। तर्हि अत्रापि कथमस्ति? छान्दोग्योपनिषदि एकः ऋषिः भवति, उषस्ति चाक्रायणः। छान्दोग्योपनिषदि एका आख्यायिका आगच्छति, तत्र एकः ऋषिः भवति, उषस्ति चाक्रायणः। तर्हि आदौ तु नाम कथा वर्तते। सः उषस्ति चाक्रायणः मटची हतेषु एवं रूपेण तस्य बहु एकत्र यत्र सः वसति तदा एवं दुर्भिक्षः जायते, अकाल न, सर्वत्र दुर्भिक्षः जायते, भोजनाय किमपि नास्ति। तदानीम् एषः उषस्ति चाक्रायणः स्वस्य प्राणरक्षार्थं ततः पलायनं करोति। अन्यत्र सः गच्छन् उद्यतः भवति। अनन्तरं स्वीयया भार्यया सह गच्छति। अनन्तरम् अत्यन्तं बुभुक्षा वर्तते, अत्यन्तं बुभुक्षा वर्तते। तर्हि सः इतस्ततः अन्वेषणं करोति। तदानीम् एकः हस्तिपकः भवति। हस्तिपकः इत्युक्ते कश्चित् ग्रामः भवति, तत्र हस्तिपालकाः निवसन्ति। सः तत्र गच्छति। अनन्तरं तत्र गत्वा वदति, अहम् अत्यन्तं बुभुक्षितः अस्मि, अतः मम कृते किञ्चित् भोजनं ददातु। इदानीं दुर्भिक्षः सर्वत्र आसीत्, किन्तु सः ग्रामः कश्चित् धनिकः ग्रामः आसीत्। अतः तत्र ये हस्तिपकाः आसन्, तर्हि सः हस्तिपकः स्वस्य हस्तीनां कृते, गजानां कृते माषान् खादयति स्म, उडद् न, तत् खादयति, भक्षयति स्म। नाम तद् गजस्य कृते आसीत्। तर्हि सः हस्तिपकः चाक्रायणस्य कृते उक्तवान्, मम सविधे इदानीं तु किमपि नास्ति, केवलम् एतदेव अस्ति न। तर्हि चाक्रायणः वदति, एतदेव ददातु। अनन्तरं चाक्रायणः तत् किञ्चित् खादति, सः यद् ददाति किञ्चित् खादति, अनन्तरं किञ्चित् भार्यायाः कृते रक्षति, भार्यायाः कृते रक्षति। अहम् अस्तु पुनः गृहं गत्वा भार्यायाः कृते दास्यामि, अस्तु। ततः परं सः यः हस्तिपकः भवति, सः ऋषि उषस्ति चाक्रायणस्य कृते वदति, जलं स्वीकुरु। तदानीम् एषः उषस्ति चाक्रायणः वदति, उच्छिष्टम् एतत् जल तो वही उच्चिष्ट है, जलम तो तर्हि सः हस्तिपकः वदति, माष वो भी तो उच्छिष्टि थे, तदपि उच्छिष्टम् आसीत् किल। तदा उषस्ति चाक्रायणः वदति, यदि माषान् न अखादिष्यम, यदि वो मांस का यदि मैं भक्षण नहीं करता, वो नहीं खाता, मेरे प्राण चले जाते, अतः प्राणरक्षार्थं मया तद् खादितं, किन्तु इदानीं तु जलम् इति अहं न पिबेयं, तथापि मम प्राणाः न गच्छन्ति। अतः अस्तु, सः पुनः गृहम् आगच्छति। अनन्तरं भार्यायाः कृते तद् ददाति, किन्तु तस्य भार्या अपि वदति, न अहमपि अन्यत्र कुत्रचित् भोजनस्य अन्वेषणार्थं गतवती, मया भोजनं प्राप्तमस्ति एवम्। अस्तु, ततः परं तस्याः भार्या वदति कि इदानीं श्रूयते कश्चित् राजा वर्तते, कश्चित् राजा वर्तते। तर्हि सः राजा, इदानीं तस्य नाम इदानीं राज्ञः विस्मरामि, सः राजा वर्तते, सः इदानीं यज्ञं कुर्वन् अस्ति। अतः भवान् अपि तत्र गच्छतु। तत्र गत्वा भवान् तत्र गच्छति, यज्ञकर्म कारयति, राजा दक्षिणां दास्यति, तर्हि अस्माकं जीवनयापनं किञ्चित् सम्यक् भविष्यति। इदानीं सः राज्ञः सविधे गतवान्, कः? उषस्ति चाक्रायणः। तर्हि राजा उक्तवान्, इदानीं तु श्वः आरभ्य, अथवा इदानीं चिन्तयतु, सः प्रातः 9 वा 10 वादने राज्ञः सविधे गतवान्,
तदा राजा उक्तवान् इदानीं तु यज्ञस्य आरम्भः भविष्यति किन्तु ततः पूर्वं मया ऋत्विजां वर्णनं कृतमस्ति। यज्ञसम्पादनाय ये पुरोहिताः ऋत्विजः आवश्यकाः भवन्ति तेषां वर्णनं मया कृतमस्ति, तेषां चयनं मया कृतमस्ति। अतः इदानीं तव कृते अहं कथमत्र प्रवेशं कारयामि? आत्मसङ्कल्पः क्रियते किल? तदानीम् एषः उषस्तिचाक्रायणः राज्ञः कृते उक्तवान् कि एवं करोतु, भवान् यावतीं दक्षिणाम् एतेभ्यः ऋत्विभ्यः ददाति तावतीमेव दक्षिणां मम कृते अपि ददातु, अहं तव कार्यं सम्पादयामि, यज्ञकार्यं तव सम्पादयामि। किन्तु सः वदति, राजा वदति, एतेषां तु चयनं मया प्रागेव कृतमस्ति, कथम् इदानीं न औट्, एवं कर्तुं न शक्यते किल? तर्हि एषः चाक्रायणः वदति, तत् कार्यम् अहं करोमि, अहं शास्त्रार्थे एतान् अपराधयामि एवं। तदानीम् एषः ये उषस्तिचाक्रायणः वर्तते सः, ये ऋत्विजः भवन्ति, इदानीं कश्चित् यज्ञः भवति तर्हि तत्र चत्वारः प्रधानाः ऋत्विजः भवन्ति, होता, अध्वर्युः, उद्गाता, ब्रह्मा। इदानीम् एतेषां चतुर्णामपि सहायार्थं पुनः चत्वारः ऋत्विजः भवन्ति। इत्युक्ते होत्रिगणः अपि चतुर्णां भवति, उद्गात्रिगणः चतुर्णां, ब्रह्मगणः चतुर्णाम्, एवं रूपेण अध्वर्युगणः अपि चतुर्णां भवति। तर्हि इदानीं यः उषस्तिचाक्रायणः अस्ति सः यः उद्गात्रिगणः वर्तते चतुर्णां, तत्र प्रस्तोता, सुब्रह्मण्य, एते उद्गात्रिगणे ये भवन्ति ऋत्विजः तेषां नामानि भवन्ति। नामानि इत्युक्ते संज्ञा भवति। एषः प्रस्तोता वर्तते, एषः सुब्रह्मण्यः वर्तते। सुब्रह्मण्य तस्य स्वीयं नाम न, तस्य दायित्वस्य नाम वर्तते। तर्हि एषः यः उषस्तिः वर्तते सः प्रस्तोतुः सविधे आगच्छति। अनन्तरं प्रस्तोतुः सविधे आगत्य तस्य कृते सः वदति, किं वदति? सः एवं वदति कि अयं यः प्रस्तावः वर्तते तस्मिन् प्रस्तावे या देवता अनुस्यूता वर्तते, अन्वायत्ता वर्तते, तां देवतां भवान् जानाति वा? यदि त्वं न जानाति तदानीं तव मूर्धापतनं भविष्यति। तदानीम् एषः प्रस्तुतः, न तां देवतां तु अहं न जानामि, तर्हि आपि बता दीजिए। तत्रत्यम् इदं वाक्यमस्ति। अतः वयं पठामः उद्गीथे नाम उद्गीतविद्यायां प्रकरणं प्रायः तदेव अस्ति। उद्गीतविद्यायां कश्चित् ऋषिः चाक्रायणः वर्तते, सः किं करोति? सः एवं वदति, प्रस्तोतर्या देवता प्रस्तावम् अन्वायत्ता, प्रस्तोतर्या, प्रस्तोतः संबोधने, प्रस्तोतः संबोधने, यथा हे मातः तद्वत् प्रस्तोतः, हे प्रस्तोतः, या देवता प्रस्तावम् अन्वायत्ता इति सः वदति कि या देवता प्रस्तावं, प्रस्तावो नाम सामभक्तिविशेषः भवति, सामप्रकारविशेषः भवति, तं प्रस्तावम् अन्वायत्ता, अन्वायत्ता इत्युक्ते अनुगता वर्तते। कथम् अनुगता वर्तते? ध्यानार्थम्। इत्युक्ते यदा ध्यानं क्रियते किल, यदा इदानीं मन्त्राणाम् उच्चारणं क्रियते तर्हि तद्विशिष्टायाः देवतायाः ध्यानं क्रियते, तर्हि सा देवता का वर्तते? तर्हि या देवता प्रस्तावं सामभक्तिम् अनुगता ध्यानार्थम् इति उपक्रम्य श्रूयते, तदानीम् एषः यः प्रस्तोता भवति सः तां देवतां न जानाति। अतः सः वदति कथमा सा देवतेति, सा देवता कथमा वर्तते, का सा देवता? तदा एषः उषस्तिचाक्रायणः वदति प्राण इति होवाच। तदा सः वदति तां च होवाच। इतः पूर्वं सः चाक्रायणः वदति कि यदि तां देवताम् अज्ञात्वा त्वं मम विदुषः निकटे प्रस्तोष्यसि, प्रस्तावं करिष्यसि, तर्हि मूर्धा ते विपतिष्यति इति सः तत्र वदति। प्राप्तं किल? अनन्तरं न इत्युक्ते
पूर्वतन एतद् दशमखण्डात् आरभ्य सा आख्यायिका अस्ति मटची हतेषु कुरुषु आटिक्या सह जायया जायया उषस्तिर्हि चाक्रायण एवं रूपेण इदम् एकादशे खण्डे अथ हैनं यजमान उवाच भगवन्तं वा अहं विविदिषामि इति उषस्तिः अस्मि। सः वदति अहम् उषस्तिः अस्मि, राज्ञः कृते वदति अहं विविदिषामि एतत् सर्वम् अहं तव कृते वदिष्यामि चाक्रायणीति होवाच। स होवाच भगवन्तं वा अहम् एभिः सर्वैः आर्त्विज्यैः पर्यैषिषम् अहं तु एभिः सर्वैः आदौ एव अहं वृणीतः अस्मि भगवो वा अहं वित्त्वा अन्यान् ऋषि तदा एतत् सर्वम् आयाति। अनन्तरं पश्यतु सः अत्र वदति चतुर्थमन्त्रात् अथ हैनं प्रस्तोत प्रस्तोता उपससाद। सः चाक्रायणः प्रस्तोता भवति, तस्य सविधे उपससाद, तस्य सविधे गच्छति। गत्वा किं वदति प्रस्तोतः या देवता प्रस्तावम् अन्वायत्ता तां चेद् अविद्वान्। तद् अविद्वान् इत्युक्ते तद् तां देवताम् अज्ञात्वा प्रस्तोष्यसि त्वं यदि प्रस्तावं करिष्यसि प्रस्तोष्यसि मूर्धा ते विपतिष्यति इति तव मूर्धा पतनं भविष्यति। तदानीं यः प्रस्तोता भवति सः भीतः जातः भोः यज्ञ करने आएगा यहाँ तो सिर ही कट जाएगा। तदा स उक्तवान् मा भगवान् अवोचत् मा इत्युक्ते मां मम कृते भगवान् भगवान् त्वम् अवोचत् मम कृते भवान् वदतु कथमा सा देवतेति। तदा एषः वदति उषस्ति प्राण इति होवाच। सा देवता प्राणः इति अस्ति। अनन्तरं सः वदति सर्वाणि हवायमानि भूतानि प्राणमेव अभिसंविशन्ति प्राणम् अभ्युपजिह्वते सैषा देवता प्रस्तावम् अन्वायत्ता तां चेद् अविद्वान् प्रस्तोष्यो मूर्धा ते विपतिष्यत तथोक्तस्य मया इति एवमेव ततः परं सः यः उद्गाता भवति तस्य सविधे अपि भवति, तस्य सविधे अपि गच्छति। अतः हैनम् उद्गाता उपससाद। यः उद्गाता भवति तस्य सविधे गच्छति उद्गात हे उद्गातः या देवता उद्गीतम् अन्वायत्ता तां चेद् अविद्वान् गास्यसि तां देवताम् अज्ञात्वा यदि त्वम् उद्गीतस्य गायनं करिष्यसि मूर्धा ते विपतिष्यति इति। मा भगवान् अवोचत् कथमा सा देवता। तदा एषः उषस्ति वदति आदित्य इति होवाच सर्वाणि हवायमानि भूतानि आदित्यम् उच्चैः सन्तं गायन्ति शेषा देवता उद्गीतम् अन्वायत्ता तां चेत् अविद्वान् उद्गास्यो मूर्धा ते विपतिष्यत यथोक्तस्य मयेति तथोक्तस्य मयेति। इदानीं यः प्रतिहर्ता भवति प्रस्तोता उद्गाता प्रतिहर्ता ऋत्विगणः ऋत्विजः भवन्ति। अत हैनं प्रतिहर्ता उपससाद हर्तर्या देवता प्रतिहारम् अन्वायत्ता तां चेद् अविद्वान् प्रतिहरिष्यसि मूर्धा ते विपतिष्यति इति। मा भगवान् अवोचत् कथमा सा देवतेति। तदानीं सः वदति अन्नमिति होवाच सर्वाणि हवानि भूतानि अन्नमेव प्रतिहरमाणानि जीवन्ति सैषा देवता प्रतिहारम् अन्वायत्ता तां चेद् अविद्वान् प्रतिहरिष्यो मूर्धा ते विपतिष्य तथोक्तस्य मयेति। एवं रूपेण इदं प्रकरणमस्ति। इदानीम् अत्र प्राण इति होवाच तर्हि एषः प्राणः कः वर्तते तस्य विचारः वर्तते। तदेव अत्र एतस्य अधिकरणस्य विषयवाक्यमस्ति सर्वाणि हवामानि भूतानि प्राणमेव अभिसंविशन्ति प्राणम् अभ्युपजिह्वते अनन्तरम् अभ्युपजिह्वते इत्युक्ते उत्पद्यन्ते प्राणमेव अभिसंविशन्ति नाम सम्यक् विशन्ति सम्यक् लीयन्ते। सर्वाणि भूतानि प्राणे एव सम्यक् लीयन्ते अनन्तरं तम् अभिलक्ष्य उद्घीयते नाम उत्पद्यन्ते इत्यर्थः। सैषा देवता प्रस्तावम् अन्वायत्ता इति। इदानीम् अत्र संशयनिर्णयो पूर्ववदेव द्रष्टव्यो। अत्र संशयः अपि पूर्ववद् इत्युक्ते पूर्वाधिकरणे यथा कथं संशयः
कि आकाशशब्दः यथा तत्र मुख्यया वृत्त्या भूताकाशे रूढः वर्तते, अनन्तरं कुत्रचित् अत्र परमात्मनः लिङ्गमपि अस्ति, तर्हि आकाशशब्दवाच्यः कः इति यथा संशयः आसीत् तद्वदेव अत्रापि संशयः वर्तते। गते अधिकरणे यथा निर्णयः कृतः तल्लिङ्गात् निर्णयः कृतः, तथैव अत्रापि निर्णयः तथैव कर्तव्यः। तर्हि तथैव कर्तव्यः, तर्हि अधिकः कः विचारः अत्र इत्युक्ते एतत्तु अतिदेशाधिकरणमस्ति। इत्युक्ते यथा तत्र आकाशशब्दस्य विषये संशयः आसीत्, तथा परं यथा निर्णयः अस्माभिः कृतः तस्मिन् अधिकरणे, तथैव अत्रापि एतदेव द्रष्टव्यमस्ति इति भाष्यकारः वदन्ति। कथं तदुच्यते? प्राणबन्धनमिहि सौम्य मनः प्राणस्य प्राणम् इति चैवमादौ ब्रह्मविषयः प्राणशब्दो दृश्यते। ब्रह्मविषयेपि प्राणशब्दः दृश्यते, प्राणस्य प्राणम् एवं सर्वम्। अनन्तरं वायुविकारे तु प्रसिद्धतरो लोकवेदयोः प्राणशब्दः वायुविकारे प्रसिद्धः वर्तते। प्राणापान इत्यादि रूपेण वायुविशेषे वायुविकारे। इदानीम् अत्र अत इह प्राणशब्देन कतरस्य उपादानं युक्तमिति भवति संशयः। किं पुनरत्र युक्तं? तदा पूर्वपक्षी वदति वायुविकारस्य पञ्चवृत्तेः प्राणस्य उपादानं युक्तं। कुतः? तत्र हि प्रसिद्धतरः प्राणशब्दः इति अवोचाम। गते अधिकरणे पूर्वपक्षी वदति वयम् उक्तवन्तः यत् प्राणशब्दः वायुविकारे एव प्रसिद्धतरः वर्तते। ननु पूर्ववद् इहापि तल्लिङ्गात् ब्रह्मणः एव ग्रहणं युक्तं सिद्धान्ती वदति। अतः सूत्रम् अत्र एवं भवेत् यत् पूर्वसूत्रात् तल्लिङ्गात् इति पदस्य अनुवृत्तिः आयाति। अतः अत एव प्राणः अत एव प्राणस्तल्लिङ्गात् इति सूत्रं भवेत् वस्तुतः। तद् अनुवृत्तिं स्वीकृत्य एवं सूत्रं भवति। सिद्धान्ती वदति यथा पूर्ववद् इहापि ब्रह्मणः एव ग्रहणं युक्तं। कुतः? अत्रापि वाक्यशेषः वर्तते। इहापि वाक्यशेषे भूतानां संवेशन उद्गमनम् एतादृशं यत् कर्म वर्तते तत् पारमेश्वरं कर्म, परमेश्वरस्य एव कर्म वर्तते, अतः पारमेश्वरं कर्म प्रतीयते। अस्तु, इदानीं पूर्वपक्षी अत्र वदति न, यः मुख्यप्राणः वर्तते तस्मिन् मुख्यप्राणे अपि भूतानां संवेशन उद्गमनस्य दर्शनात्। मुख्येपि प्राणे यः मुख्यप्राणः अस्ति तस्मिन् मुख्यप्राणे अपि भूतानां संवेशनम् उद्गमनं च दृश्यते। कथम्? इदानीं तत्र विचारः एवमस्ति कि अत्र वाक्यशेषे सर्वाणि हवा इमानि भूतानि इति पदस्य प्रयोगः अस्ति किल, कि सर्वेषां भूतानाम् उत्पत्तिः प्राणाद् भवति, अनन्तरं प्राणे एव इमानि सर्वाणि भूतानि लीयन्ते। इदानीं पूर्वपक्षी वदति अत्र भूतशब्देन आकाशादीनामेव ग्रहणं कर्तव्यम् इति तु कश्चित् निर्बन्धः नास्ति। भूतम् इत्युक्ते यद् भवति, यस्य उत्पत्तिर्भवति तद्भूतं। तर्हि अस्माकं शरीरमपि भूतम् अस्ति, अस्माकम् इन्द्रियाणि अपि भूतानि वर्तन्ते, अनन्तरम् एतेषां पञ्चमहाकाशादीनामपि उत्पत्तिः भवति, अतः एतानि अपि भूतानि वर्तन्ते। एतानि अत्यन्तं बृहन्ति वर्तन्ते, अतः महाभूतानि तेषां संज्ञा। अतः इन्द्रियाणि अपि भूतानि वर्तन्ते। अतः अत्र भूतशब्देन इन्द्रियाणामपि ग्रहणं कर्तुं शक्यते। तर्हि यदा कश्चित् पुरुषः स्वपीति तदानीं सर्वाणि इन्द्रियाणि प्राणे लीनानि भवन्ति। अनन्तरं यदा सः पुरुषः जागर्ति तदानीं सर्वाणि इमानि इन्द्रियाणि भूतानि प्राणाद् एव उत्पद्यन्ते पुनः। तर्हि यः मुख्यप्राणः वर्तते सः मुख्यप्राणः अत्र इन्द्रियाणाम् उत्पत्तिकारणम् इन्द्रियाणां लयकारणम् अस्ति। यदा शयनं कुर्मः तर्हि इदानीं शयनं कुर्मः तदानीम् अस्माकं ज्ञानेन्द्रियाणि कार्याणि न कुर्वन्ति, प्राणे एव विलीयन्ते। तर्हि कार्यं न कुर्वन्ति इत्युक्ते तदानीम् एतानि नष्टानि तु न भवन्ति। तर्हि एतानि कुत्र गच्छन्ति? प्राणे विलीयन्ते। प्राणे एतेषां लयः भवति। अनन्तरं यदा प्रबोधः भवति तदानीं पुनः प्राणादेव एतेषाम् उत्पत्तिः जायते। प्राणादेव एतेषाम् उत्पत्तिः एतत्। अतः पूर्वपक्षी वदति एवं हि आम्नायते, श्रुतिरपि वदति। कथं? यदा वै पुरुषः स्वपीति, कश्चित् पुरुषः यदा स्वपीति तदानीं किं भवति?
प्राण प्राणं तर्हि वागम्य प्राणं तर्हि वाग अप्येति न? प्राणं चक्षुः प्राणं श्रोत्रम् इत्युक्ते वाक् प्राणम् अप्येति वागिन्द्रियं प्राणम् अप्येति प्राणं अप्येति न प्राप्नोति प्राणं प्राप्नोति इत्युक्ते प्राणे लीना भवति वाक् प्राणं चक्षुः चक्षुरपि प्राणम् अप्येति प्राणं श्रोत्रं प्राणं मनः एवम् इत्युक्ते सर्वं प्राणे अप्येति स यदा प्रबुध्यते सः पुरुषः यदा प्रबुध्यते तदानीं प्राणादेव अधि पुनर्जायन्ते तदानीं प्राणादेव एतानि सर्वाणि पुनः जायन्ते इति एतत् श्रुतिरपि वदति अपि च अस्माकं प्रत्यक्षः अनुभवः अपि तथैव अस्ति कि प्रत्यक्षं चैतत् स्वापकाले प्राणवृत्तौ अपरिलुप्यमानायाम् इन्द्रियवृत्तयः परिलुप्यन्ते कि स्वापकाले अस्माकम् इयं या प्राणवृत्तिः वर्तते सा प्राणवृत्तिः लुप्ता न भवति इत्युक्ते स्वापकाले प्राणाः नष्टाः न भवन्ति प्राणः स्वस्य कार्यं करोति प्राणसञ्चरणं शरीरे भवति स्वापकाले किन्तु अतः प्राणवृत्तौ अपरिलुप्यमानायाम् इत्युक्ते अपरिलुप्यमानायां प्राणवृत्तौ इन्द्रियवृत्तयः परिलुप्यन्ते याः इन्द्रियवृत्तयः वर्तन्ते चक्षुरिन्द्रियस्य वृत्तिः करणेन्द्रियस्य मनसः एवम् इन्द्रियवृत्तयः याः वर्तन्ते ताः स्वापकाले अपरिलुप्यमानायां प्राणवृत्तौ परिलुप्यन्ते काः इन्द्रियवृत्तयः इत्युक्ते इन्द्रियाणि मुख्यप्राणे लीनानि भवन्ति इति प्रत्यक्षमपि अस्ति प्रबोधकाले च प्रादुर्भवन्ति इति एवं किल प्रबोधकाले पुनः एतानि प्रादुर्भवन्ति इति अनन्तरम् इन्द्रियसारत्वाच्च एवं इन्द्रियसारत्वाच्च भूतानाम् अविरुद्धो मुख्ये प्राणेपि भूतसंवेशन उद्गमनवादी वाक्यशेषः इदानीम् अत्र यः वाक्यशेषः वर्तते यः वाक्यशेषः कः कि सर्वाणि हवा इमानि भूतानि प्राणमेव अभिसंविशन्ति एतत् वाक्यशेषः वर्तते तर्हि इन्द्रियसारत्वाच्च भूतानाम् इन्द्रियसारत्वम् इति स्वीक्रियते कथम् इत्युक्ते अत्र एवं कश्चित् प्रश्नः भवितुमर्हति कि इन्द्रियाणां प्राणे लयोदयो श्रूयेते इयं या श्रुतिः वर्तते तत्र तस्यां श्रुतौ इन्द्रियाणां प्राणे एव लयः उदयश्च लयोदयौ श्रूयेते तावता महाभूतादि प्रतिपादकः यः वाक्यशेषः वर्तते सः वाक्यशेषः कथमत्र संगच्छते तदा सः वदति इन्द्रियसारत्वात् इति सः वदति इन्द्रियसारत्वात् इत्युक्ते इन्द्रियाणि यानि सन्ति तानि इन्द्रियाणि लिङ्गात्मरूपाणि वर्तन्ते अनन्तरम् इत्युक्ते अस्माभिः किञ्चित् एवं द्रष्टव्यम् एतेषां वेदान्तदर्शनरीत्या इन्द्रियाणाम् उत्पत्तिः कथं भवति तर्हि इन्द्रियाणाम् उत्पत्तिः अपञ्चीकृत महाभूतानां यः सत्व अंशः वर्तते ततः एतेषाम् इन्द्रियाणाम् उत्पत्तिः भवति न ज्ञायते वेदान्तसारे इयं प्रक्रिया आगच्छति कि एतेषाम् इन्द्रियाणाम् उत्पत्तिः यथा परमेश्वरस्य इच्छावशात् यदा मायावृत्तयः जायन्ते तर्हि आदौ मायातः तत् चैतन्यविशिष्टः ईश्वरः भवति ततः आदौ अपञ्चीकृतभूतानाम् उत्पत्तिः भवति अपञ्चीकृतभूतानाम् इत्युक्ते तन्मात्राणाम् उत्पत्तिः शब्द स्पर्श रूप रस गन्ध तन्मात्राणाम् उत्पत्तिः भवति तेषाम् अपञ्चीकृतभूतानि इति संज्ञा वर्तते अनन्तरं तानि त्रिगुणात्मकानि वर्तन्ते तर्हि तेषां क्रमशः यः सत्त्वगुणः वर्तते तस्मात् सत्त्वगुणात् एतेषाम् इन्द्रियाणाम् उत्पत्तिः भवति यथा आकाशस्य सत्त्व अंशात् करणेन्द्रियस्य उत्पत्तिः वायो अपञ्चीकृत वायोः सत्त्व अंशात् त्वगिन्द्रियस्य उत्पत्तिः एवं रूपेण क्रमशः तत्र सत्त्व अंशात् एतेषाम् अतः इमानि यानि इन्द्रियाणि सन्ति तानि इन्द्रियाणि
अपञ्चीकृत भूतानां साराणि वर्तन्ते, तेषां सारः वर्तते। अतः इन्द्रियसारत्वाच् भूतानाम् अविरुद्धो मुख्ये प्राणेऽपि भूतसंवेशन उद्गमनवादी वाक्यशेषः। अनन्तरम् अत्र उच्यते, पूर्वपक्षी वदति अपि च आदित्योन्नं च उद्गीत प्रतिहारयो देवते प्रस्तावदेवतायाः प्राणस्य अनन्तरं निर्दिश्येते। अनन्तरं किमस्ति, पूर्वपक्षी एवं वदति, अत्र यदि प्राणशब्देन ब्रह्मणः ग्रहणं क्रियते, मुख्यप्राणं परित्यज्य ब्रह्मणः ग्रहणं क्रियते तर्हि अस्माभिः इदानीम् आख्यायिका पठिता, तदानीं सः उषस्ति चाक्रायणः, सः उद्गातुः सविधे गच्छति। अनन्तरं तत्र वदति इयं या उद्गीते या देवता अन्वायत्ता वर्तते सा आदित्य वर्तते। अनन्तरं पुनः यः प्रतिहारः भवति तस्य सविधे गच्छति, तत्र अन्नम् इति देवता इति वदति। इत्युक्ते प्राणस्य अनन्तरम् आदित्यस्य अन्नस्य च वर्णनं प्राप्यते। इत्युक्ते तर्हि आदित्यः अपि ब्रह्म, अन्नमपि ब्रह्म इति आयाति। अनन्तरम् इत्युक्ते ब्रह्मणः अनन्तरमपि कस्यचित् निर्देशः अस्ति इति तु असङ्गतम् अस्ति। सर्वान्ते यस्य निर्देशः भवति तदेव ब्रह्म भवति, यथा आनन्दमयादिकरणे। अतः सः वदति अपि च आदित्योन्नं च उद्गीत प्रतिहारयोः देवते प्रस्तावदेवतायाः प्राणस्य अनन्तरं निर्दिश्यते, न च तयोर्ब्रह्मत्वम् अस्ति। आदित्यस्य अपि च अन्नस्य ब्रह्मत्वं नास्ति। तत् सामान्याच्च तद्वदेव यथा आदित्यस्य अन्नस्य च यथा ब्रह्मत्वं नास्ति, तत् सामान्याच्च प्राणस्यापि न ब्रह्मत्वं, तद्वत् प्राणस्यापि ब्रह्मत्वं न भवेत् तत्र इति। इत्येवं प्राप्ते सूत्रकार आह अत एव प्राण इति, तल्लिङ्गात् इति पूर्वसूत्रे निर्दिष्टं, तद् एतस्य पदस्य ततः अनुवृत्ति आयाति, है ना। इत्युक्ते तर्हि सूत्रार्थः कः कि अत एव तल्लिङ्गात् प्राणशब्दमपि परं ब्रह्म भवितुम् अर्हति, है ना। कथं तदुच्यते, प्राणस्यापि हि ब्रह्मलिङ्गसम्बन्धः श्रूयते। तदुच्यते सर्वाणि हवा इमानि भूतानि प्राणमेव अभिसंविशन्ति प्राणम् अभ्युपजिह्वते इति। तर्हि प्राणनिमित्तौ सर्वेषां भूतानाम् उत्पत्ति प्रलयो उच्यमानौ, इत्युक्ते सर्वेषामपि भूतानाम् उत्पत्ति प्रलयौ उच्यमानौ यौ वर्तेते तौ प्राणस्य ब्रह्मतां गमयतः, है ना। तर्हि एताभ्याम् उत्पत्ति प्रलयाभ्याम् अयं प्राणः ब्रह्म इति बोधयति, है ना। तदा पूर्वपक्षी वदति ननु उक्तं मुख्य प्राण परिग्रहेपि संवेशन उद्गमन दर्शनम् अविरुद्धम्। यदि प्राण शब्देन मुख्य प्राणस्य ग्रहणं क्रियते तदानीमपि भूतानाम् इत्युक्ते इन्द्रियाणां मुख्य प्राणे लयः भवति, ततः उद्गमनमपि भवति, तदपि अविरुद्धमेव अस्ति किल। तर्हि मुख्य प्राणस्य एव ग्रहणं क्रियताम्, न। तदा अत्र उच्यते अपि च सः एवं वदति स्वापप्रबोधयोर्दर्शनादिति तथा अस्माकम् अनुभवः अपि वर्तते। अत्र उच्यते स्वापप्रबोधयोः इन्द्रियाणामेव केवलानां प्राणाश्रयत्वं। केवलं स्वापप्रबोधयोः इत्युक्ते तस्मिन्नेव काले इन्द्रियाणामेव केवलानां प्राणाश्रयम्, इन्द्रियाणामेव तत्र प्राणे लयः भवति। अनन्तरं संवेशनं नाम उद्गमनं दृश्यते, न सर्वेषां भूतानां तु स्वापकाले प्राणे लयः न भवति, केवलम् इन्द्रियाणामेव लयः भवति किल। इन्द्रियाणां लयः तत्तु वयमपि अङ्गीकुर्मः, किन्तु अत्र तु वाक्यशेषे किमस्ति, सर्वाणि हवा इमानि भूतानि, सर्वेषां भूतानाम् अत्र उक्तमस्ति। इह तु सेन्द्रियाणाम् इंद्रियसहितानां सशरीराणां च जीवाविष्टानां भूतानां, है ना, सर्वाणि हवा इमानि भूतानि इति श्रुतिः अस्ति किल। अतः उच्यते अतः अत्र मुख्यप्राणस्य ग्रहणं न भवितुम् अर्हति। यदापि भूतश्रुतिर्महाभूतविषया परिगृह्यते तदापि ब्रह्मलिङ्गत्वम् अविरुद्धम्। अनन्तरं है ना, यदापि भूतश्रुति इत्युक्ते सर्वाणि हवा इमानि भूतानि
इति तत्र भूतशब्देन महाभूतानां परिग्रहणं क्रियते तदानीमपि तत्र प्राणशब्दवाच्यं ब्रह्मैव भवति अतः तदापि ब्रह्मलिङ्गत्वं यदस्ति तदा अविरुद्धमस्ति ननु सहापि विषयैः इन्द्रियाणां स्वापप्रबोधयोः प्राणेप्ययः प्राणाच्च प्रभवं शृणुमः इदानीं पूर्वपक्षी वदति न अत्र विषयसहितभूतानां प्राणे लयः श्रुतौ उक्तम् अस्ति तदा पूर्वपक्षी वदति तदपि मुख्यप्राणपक्षेपि योजयितुं शक्यते इत्युक्ते भूतानाम् इत्युक्ते इन्द्रियाणां विषयसहितेन इन्द्रियाणां तत्तत् ये विषयाः सन्ति इत्युक्ते इन्द्रियाणां यदा प्राणे लयः भवति ततः परम् इन्द्रियाणाम् अभावे विषयस्य ग्रहणं तु न भवति इत्युक्ते विषयसहितस्य इन्द्रियस्य अथवा विषयसहितानाम् इन्द्रियाणां स्वापप्रबोधयोः प्राणे लयः भवति तर्हि सर्वाणि हवा इमानि भूतानि तद्वाक्यशेष उपपद्यते तदा उच्यते प्राणे अपि च वयं तथा शृणुमः अपि कौशीतकी उपनिषदि इति यदा सुप्तः यदा कश्चित् सुप्तः पुरुषः भवति स्वप्नं न कञ्चन पश्यति कञ्चन अपि स्वप्नं यदा न पश्यति इत्युक्ते सुषुप्तिदशायाम् अथ तदानीम् अस्मिन् प्राणे एव एकधा भवति तदानीं वस्तुतः सर्वाणि इन्द्रियाणि प्राणे एव एकधा भवति तद एनं वाक् सर्वैः नामभिः सहाप्येति तदा इयं या वाक् वर्तते तर्हि वागिन्द्रियस्य कार्यं किम् अस्ति नाम इत्युक्ते शब्दस्य उच्चारणं तर्हि सर्वैः नामभिः सह इयं या वाक् वर्तते सा प्राणे लीना भवति इति तत्र उच्यते अनन्तरम् एवमेव क्रमशः सर्वेषाम् इन्द्रियाणां तत्र वर्णनमस्ति तत्रापि तल्लिङ्गात् प्राणशब्दं तदा अत्र सिद्धान्ते वदति तत्रापि तल्लिङ्गात् इत्युक्ते सर्वाणि हवा इमानि भूतानि अथवा सविषयाणि इमानि इन्द्रियाणि प्राणे लीनानि भवन्ति वस्तुतः तदपि ब्रह्मलिङ्गमेव अस्ति अनन्तरं यद् पूर्वपक्षिणा उक्तं यत् पुनः अन्नादित्यसन्निधानात् अत्र प्राणस्य कथनम् आदित्येन अन्नेन च सहितं कथनं कृतमस्ति तर्हि अन्नादित्यसन्निधानात् प्राणस्य अब्रह्मत्वम् इति पूर्वपक्षिणा युक्तं तद अयुक्तम् अस्ति कुतः कथम् अयुक्तं तदुच्यते वाक्यशेषबलेन अत्र वाक्यशेषबलेन अस्माभिः निर्णयः क्रियते अतः वाक्यशेषबलेन प्राणशब्दस्य ब्रह्मविषयतायां वाक्यशेषबलेन यदा अत्र प्राणशब्दः ब्रह्मविषयः वर्तते इति यदा निश्चितः भवति तर्हि ब्रह्मविषयतायां प्रतीयमानायाम् इति यदा नाम प्रतीयते तदानीं सन्निधानस्य अकिञ्चित्करत्वात् तदानीम् इयं या सन्निधिः वर्तते इत्युक्ते प्राणशब्दः ब्रह्मविषयकः इति यदा निश्चितः वर्तते वाक्यशेषबलात् तदानीं भवतु नाम अयं प्राणः आदित्येन सह पठितः वा अन्येन सह पठितः तर्हि इयं या सन्निधिः वर्तते सा सन्निधिः इदानीं किमपि कर्तुं न शक्नोति अतः सान्निध्यस्य अकिञ्चित्करत्वात् इदानीं सन्निधिः किमपि कर्तुं न शक्नोति भवति खलु वै बुलेट् प्रूफ् जेकेट् यदि धारितमस्ति तर्हि इदानीं यदि बुलेट् आगच्छति सन्निधिः शरीरेण सह भवति तदानीमपि तत् किमपि कर्तुं न शक्नोति तद्वदेव अनन्तरं पूर्वपक्षिणा उक्तं यत् पुनः प्राणशब्दस्य पञ्चवृत्तौ इत्युक्ते प्राणापान उदाने एते भेदाः ये भवन्ति किल ते पञ्चवृत्तौ प्रसिद्धतरत्वं प्राणशब्दः पञ्चवृत्त्यात्मके वायुविशेषे प्रसिद्धः वर्तते इति पूर्वपक्षिणा यदुक्तं तद् आकाशशब्दस्य एव प्रतिविधेन यथा अस्माभिः आकाशशब्दस्य खण्डनं कृतं यद्यपि आकाशशब्दः भूताकाशे प्रसिद्धः वर्तते तथापि तत्र प्रसिद्धिबलेन आगतस्य भूताकाशस्य ग्रहणम् अकृत्वा ब्रह्मणः एव तत्र यथा ग्रहणं क्रियते तद्वदेव अत्रापि द्रष्टव्यं तस्मात् सिद्धं प्रस्तावदेवतायाः प्राणस्य ब्रह्मत्वम् अतः अत्र प्रस्तावदेवताया वर्तते सा सः प्राणः ब्रह्म वर्तते इति अस्तु इदानीम् अत्रापि वृत्तिकाराणां किञ्चित् भिन्नं व्याख्यानमस्ति तदपि भाष्यकाराः सूचयन्ति अत्र केचित् उदाहरन्ति अत्र केचित् एवम् उदाहरन्ति प्राणस्य प्राणं प्राणबन्धनं हि सौम्य मनः इति च तद् अयुक्तं नाम
अत्र सिद्धान्तनिरूपणावसरे एतद् उदाहरणं दत्तमस्ति प्राणस्य प्राणम् अथवा प्राणबन्धनं हि सौम्यमनः एतद् वस्तुतः अयुक्तम् अस्ति शब्दभेदात् प्रकरणाच्च संशय अनुपपत्तेः इत्युक्ते प्राणस्य प्राणम् इत्यत्र तु शब्दस्य भेदः वर्तते अतः शब्दभेदात् अत्र संशयः एव न भवति वस्तुतः कथं तद् उदाहरणं दीयते यथा पितुः पितेति पितुः पिता तर्हि तत्र शब्दभेदः वर्तते शब्दभेदः अस्ति एकः शब्दः पितुः षष्ठ्यन्तः शब्दः वर्तते एकः प्रथमान्तः शब्दः वर्तते तर्हि षष्ठ्यन्तः यः पिता वर्तते सः भिन्नः वर्तते प्रथमान्तः यः पिता वर्तते सः भिन्नः अस्ति एक एव पुरुषः नास्ति इमौ द्वौ अपि भिन्नौ पुरुषौ पितुः पिता तर्हि पिता तर्हि पितुः पिता तर्हि पिता कश्चित् भिन्नः वर्तते पितुः पिता कश्चित् भिन्नः वर्तते तद्वदेव तथा पितुः पितेति प्रयोगे अन्यः पिता षष्ठी निर्दिष्टः अन्यः प्रथमा निर्दिष्टः पितुः पिता इति गम्यते तद्वद् प्राणस्य प्राणम् इति शब्दभेदात् प्रसिद्धात् प्राणाद् अन्यः प्राणस्य प्राण इति निश्च्यते प्राणस्य प्राणं तर्हि प्राणशब्देन यः प्रसिद्धः प्राण पञ्चवृत्त्यात्मकः प्राणः वर्तते तस्यापि प्राणम् इत्युक्ते तत् प्राणं ब्रह्म वर्तते इति तत्र तु संशयः एव नास्ति यतोहि शब्दभेदः वर्तते इति वार्तिककाराः वदन्ति न हि स एव तस्येति भेदनिर्देशारोहो भवति इत्युक्ते न हि स एव हि तस्य एवं रूपेण तत्र भेदनिर्देशः न भवितुम् अर्हति सः भिन्नः भवति तस्य भिन्नः भवति कथं तदुच्यते यस्य च प्रकरणे यो निर्दिश्यते नामान्तरेणापि स एव तत्र प्रकरणी निर्दिष्ट इति गम्यते कथं तदा उच्यते उदाहरणेन यथा ज्योतिषोमाधिकारे मीमांसायां वसन्ते वसन्ते ज्योतिषा यजेत इदानीं पश्यतु एकं वाक्यं तु एवमस्ति ज्योतिष्टोमेन स्वर्गकामो यजेत अस्ति किल ज्योतिष्टोमेन स्वर्गकामो यजेत तत्र ज्योतिः इति पदं यागवाचकमस्ति ज्योतिष्टोम यागवाचकमस्ति अत्र कथमस्ति वसन्ते वसन्ते ज्योतिषा यजेत इत्यत्र पश्यतु ज्योतिषा इत्यत्र ज्योतिः शब्दो ज्योतिष्टोम विषयो भवति ज्योतिषा अत्र केवलं ज्योतिः इत्येव शब्दः वर्तते ज्योतिषा तृतीयान्तं पदमस्ति तर्हि अत्र ज्योतिः शब्दः ज्योतिष्टोम विषयो भवति तथा परस्य ब्रह्म किमर्थम् अत्र ज्योतिः शब्दः ज्योतिष्टोम विषयकः भवति यतोहि अत्र ज्योतिष्टोम यागस्य प्रकरणमस्ति अतः ज्योतिष्टोमाधिकारः वर्तते अत्र तद्वदेव तथा परस्य ब्रह्मणः प्रकरणे प्राणबन्धनं हि सौम्यमनः एतद् वाक्यं परब्रह्मणः प्रकरणे पठितमस्ति इदं वाक्यम् अतः प्राणबन्धनं हि सौम्यमनः इति श्रुतः प्राणशब्दः वायुविकारमात्रं कथम् अवगम्येत तर्हि ब्रह्मणः प्रकरणे पठितः प्राणशब्दः ब्रह्मवाचकः एव भवेत् सः प्राणशब्दः वायुविकारवाचकः कथं भवेत् न भवितुमर्हति अतः संशय अविषयत्वात् नैतद् उदाहरण युक्तम इसलिए संशय और उदाहरण ये जो दोनों यहाँ पूर्व पक्षी में जो दिए हैं वह युक्त नहीं तद उदाहरण युक्तम नास्ति अनन्तरं प्रस्ताव देवतायां तु प्राणे संशय पूर्व पक्ष निर्णया उपपादिताः न वृत्तिकाराणां किञ्चित् अत्र मतान्तरम् अस्ति इत्युक्ते वृत्तिकाराणां रीत्या अत्र वस्तुतः एतद् एकमेव अधिकरणम् अस्ति अधिकरणं भिन्नमपि न भवेत् आकाशस्थलिङ्गात् अतएव प्राणः एवम् एकं सूत्रं कर्तुं शक्यते तेषां मते तु अतः तेषां मते एकमेव अधिकरणं भिन्नम् अधिकरणमेव मास्तु किन्तु भगवत्पादैः एतत् भिन्नम् अधिकरणम् इति स्वीकृत्य व्याख्यानं कृतमस्ति अस्तु श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतो वन्दे भगवतो पुनः